ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानल।